यानि यानि ते त्वं सोमासि विश्वदाः पवमान ऋतुभिः कवे पवस्व जनयन्निशोभिविश्वानि वार्या सखा सखिभ्य ऊतये तव शुक्रासो अर्चयो दिवस्पृष्ठे वितन्वते पवित्रं सोमधामभिः तवेमे सप्तसिन्धवः प्रशिशं सोमसिस्रदे तुभ्यं धावन्ति धेनवाः प्रसोमया हि धारया सुत इन्द्राय मत्सरः दधानो अक्षितिश्रवाः समुत्वाधीभिरस्वरन् हिन्वतीः सप्तजामयाः विप्रमाजा विवस्वदः मृजन्ति त्वा समग्रुवो ये जीरावधिष्वणि रेभो यदज्यसेवने पवमानस्य ते कवे वाजिन्सर्गा असृक्षता अर्वन्तो न श्रवस्यवाः अच्छाकोशं मधुश्चुदमसुर्ग्रं वारे अव्यये अवावशन्तधीतयाः अच्छा समुद्रमिन्दवोस्तङ्गावो न धेनवाः अक्मन्नृतस्य योनिमा प्रण इन्दो महेरण आपो अर्शन्ति सिन्धवः यद्गोभिर्वासयिष्यसे अस्य ते सख्ये वयं यक्षन्तस्तोतयः इन्दो सखित्वमुष्मसि आपवस्वगविष्टये महेशो ओमनृचक्षसे इन्द्रस्य जठरे विशा महां असि सोमज्येष्ठ उग्राणामिन्द ओजिष्ठः युद्ध्वा सञ्छश्वज्जिगेथ य उग्रेभ्यश्चिदोजीयाञ्छूरेभ्यश्चिच्छूरतरः भूरिदाभ्यश्चिन्मंहीयान् त्वं सोमसूर एषस्तोकस्य साता तनूनां वृणीमहे सख्याय वृणीमहे युज्याय अग्न आयूंषि पवस आसुवोर्जमिषञ्चनः आरेबाधस्वदुच्छुनाम् अग्निर्षिः पवमानः पाञ्चजन्यः पुरोहितः तमीमहे महागयम् अग्ने पवस्वस्वपा अस्मे वर्चस्सु वीर्यम् दधद्रयिं मयि पोषम् पवमानो अतिसृधोऽभ्यर्षति सुष्टुतिं सूरो न विश्वदर्शतः समरमृजान आयुभिः प्रयस्वान् यानि ते त्वं सोमासि विश्वदाः पवमान ऋतुभिः कवे पवस्व जनयन्निशोभिविश्वानि वार्या सखा सखिभ्य ऊतये तव शुक्रासो अर्चयो दिवस्पृष्ठे वितन्वते पवित्रं सोमधामभिः तवेमे सप्तसिन्धवः प्रशिशं सोमसिस्रदे तुभ्यं धावन्ति धेनवाः प्रसोमया हि धारया सुत इन्द्राय मत्सरः दधानो अक्षितिश्रवाः समुत्वाधीभिरस्वरन् हिन्वतीः सप्तजामयाः विप्रमाजा विवस्वदः मृजन्ति त्वा समग्रुवो ये जीरावधिष्वणि रेभो यदज्यसेवने पवमानस्य ते कवे वाजिन्सर्गा असृक्षता अर्वन्तो न श्रवस्यवाः अच्छाकोशं मधुश्चुदमसुर्ग्रं वारे अव्यये अवावशन्तधीतयाः अच्छा समुद्रमिन्दवोस्तङ्गावो न धेनवाः अक्मन्नृतस्य योनिमा प्रण इन्दो महेरण आपो अर्शन्ति सिन्धवः यद्गोभिर्वासयिष्यसे अस्य ते सख्ये वयं यक्षन्तस्तोतयः इन्दो सखित्वमुष्मसि आपवस्वगविष्टये महेशो ओमनृचक्षसे इन्द्रस्य जठरे विशा महां असि सोमज्येष्ठ उग्राणामिन्द ओजिष्ठः युद्ध्वा सञ्छश्वज्जिगेथ य उग्रेभ्यश्चिदोजीयाञ्छूरेभ्यश्चिच्छूरतरः भूरिदाभ्यश्चिन्मंहीयान् त्वं सोमसूर एषस्तोकस्य साता तनूनां वृणीमहे सख्याय वृणीमहे युज्याय अग्न आयूंषि पवस आसुवोर्जमिषञ्चनः आरेबाधस्वदुच्छुनाम् अग्निर्षिः पवमानः पाञ्चजन्यः पुरोहितः तमीमहे महागयम् अग्ने पवस्वस्वपा अस्मे वर्चस्सु वीर्यम् दधद्रयिं मयि पोषम् पवमानो अतिसृधोऽभ्यर्षति सुष्टुतिं सूरो न विश्वदर्शतः यानि ते त्वं सोमासि विश्वदाः
पवमान ऋतुभिः कवे पवस्व जनयन्निशोभिविश्वानि वार्या सखा सखिभ्य ऊतये तव शुक्रासो अर्चयो दिवस्पृष्ठे वितन्वते पवित्रं सोमधामभिः तवेमे सप्तसिन्धवः प्रशिशं सोमसिस्रदे तुभ्यं धावन्ति धेनवाः प्रसोमया हि धारया सुत इन्द्राय मत्सरः दधानो अक्षितिश्रवाः समुत्वाधीभिरस्वरन् हिन्वतीः सप्तजामयाः विप्रमाजा विवस्वतः मृजन्ति त्वा समग्रुवो ये जीरावधिष्वणि रेभो यदज्यसेवने पवमानस्य ते कवेवाजिन्सर्गा असृक्षता अर्वन्तो न श्रवस्यवाः अच्छाकोशं मधुश्चुदमसुर्ग्रं वारे अव्यये अवावशन्तधीतयाः अच्छा समुद्रमिन्दवोस्तङ्गावो न धेनवाः अक्मन्नृतस्य योनिमा प्रण इन्दो महेरण आपो अर्षन्ति सिन्धवः यद्गोभिर्वासयिष्यसे अस्य ते सख्ये वयं यक्षन्तस्त्वोदयः इन्दो सखित्वमुष्मसि आपवस्वगविष्टये महेशो ओमनृचक्षसे इन्द्रस्य जठरे विशा महां असि सोमज्येष्ठ उग्राणामिन्द ओजिष्ठः युद्ध्वा सञ्छश्वज्जिगेथ य उग्रेभ्यश्चिदोजीयाञ्छूरेभ्यश्चिच्छूरतरः भूरिदाभ्यश्चिन्मंहीयान् त्वं सोमसूर एषस्तोकस्य साता तनूनां वृणीमहे सख्याय वृणीमहे युज्याय अग्न आयूंषि पवस आसुवोर्जमिषञ्चनः आरेबाधस्वदुच्छुनाम् अग्निर्षिः पवमानः पाञ्चजन्यः पुरोहितः तमीमहे महागयम् अग्ने पवस्वस्वपा अस्मे वर्चस्सु वीर्यम् दधद्रयिं मयि पोषम् पवमानो अतिसृधोऽभ्यर्षति सुष्टुतिं सूरो न विश्वदर्शतः समरमृजान आयुभिः प्रयस्वान् सुमङ्गलीर्यं वधूरिमागं समेत पश्यता सौभाग्यमस्यै दत्त्वायादः संविपरेतना यो वेदां ब्रह्मणो वेद अमृतेनावृतां पुरीं तस्मै ब्रह्मज ब्रह्मज युः कीर्तिं प्रजां ददुः भागधेयेनैवैनं प्रणयति ब्राह्मण आरुषेयवर्धयेत् ब्राह्मणो वै सर्वा देवताः सर्वाभिरेवैनं देवताभिरुद्धरति यावदेर्वै देवतास्ताः सर्वा वेदविधि ब्राह्मणे वसन्ति तस्मात् ब्राह्मणेभ्यो वेदविद्भ्यो दिवे दिवे नमस्कुर्यान्ना श्रीरङ्गीर्तये देदा एव देवता प्रीणाति पर्याप्त्यानन्तरायाय सर्वस्त्वमोदिरात्र उत्तममहर्भवति सर्वस्याप्त्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं जयति सञ्जीव शरदो वर्धमान इत्यपरिगमो भवति शतमिति शतं दीर्घमायुर्मरुतयेन वर्धयन्ति शतमेनमेव शतात्मानं भवति शतमनन्तं भवति शतमैश्वर्यं भवति शतमिति शतं दीर्घमायुः अग्ने यशस्विञ्जसेमपर्पयेन्द्रावतीमपतिमिहावः अयं मूर्धा परमेष्ठे सुवर्चा समानानामुत्तमः श्लोको अस्तु पश्यति पौत्रम् प्रजया पशुभिर्मिथुनैर्जायते यस्यैवं विदुषोऽग्निहोत्रं जुह्वति यवोजेन देवं वेद शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति तथास्तु तथास्तु
तथास्तु तथा